हरे नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द दशकं 20 ऋषभदेवर चरित्रम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेत्रराजात् उदितो हि नाभिः त्वां दृष्ट्वा निष्टधमिष्टिमध्ये तवैव दुष्टै हृदयज्ञकर्मा अभिष्टुदस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुधमध्यमानः स्वयं जनिष्येगमिति ब्रुवानः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामदमेरुदेव्यां त्वमंशदो वो वृषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी पृथिराज्यभारं निधाय नाभिः सगमेरुदेव्या तपोवनं प्राप्य भवन्निषेवी तपोवनं प्राप्य भवन्निषेवी कथः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतातमर्षा ववर्षणास्मिन् जनाभवर्षे यथा तथा त्वं निजयोगशक्त्या स्ववर्षमेण व्यदधा सुवर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अदोद्वगन्नात्मरदाशयोभिः अजीजनस्तत्र शतं धनूजान् येषां क्षितीशो परदोग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वभालयन् भारतवर्षखण्डान् सैकाद्वशीदस्तवर्षेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुदेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमगम्स्य वृद्धिम् अधो जडोन्मत्तपिशाचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीनः सयुवृधं को मृगकाकचर्यां चिरं चानाभ्यपरं स्वरूपं दवाहृदाङ्कः कुडकाचले त्वं तापान् ममापा कुरुवातनाथ हरे नमः गुरुवायूरप्पा चरणं नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।